श्री सीतारामचंद्राभ्यां नमः। श्रीमद्वाल्मीकीय रामायणं बालकांडं चतुर्दशः सर्गः। संवत्सरे पूर्णे तस्मिन् प्राप्ते तुरंगमे सरैवाश्चोत्तरे तीरे राज्ञो यज्ञोऽभ्यवर्तत। ऋष्यशृङ्गं पुरस्कृत्य कर्मचक्रुर्द्विजर्षभाः अश्वमेधे महायज्ञे राज्ञोऽस्य सुमहात्मनः। कर्म कुर्वन्ति विधिवत् याजका वेदपारगाः यथा विधि यथा न्यायं परिक्रामन्ति शास्त्रतः। प्रवर्ग्यं शास्त्रतः कृत्वा तथैवोपसदं द्विजाः चक्रुश्च विधिवत् सर्वम् अधिकं कर्म शास्त्रतः। अभिपूज्य तदा हृष्टाः सर्वे चक्रुर्यथा विधि प्रातः सवनपूर्वाणि कर्माणि मुनिपुङ्गवाः। ऐन्द्रश्च विधिवद्दत्तो राजा चाभिषुतो नघः माध्यं दिनं च सवनं प्रावर्तत यथाक्रमम्। तृतीय सवनं चैव राज्ञोऽस्य सुमहात्मनः चक्रुस्ते शास्त्रतो दृष्ट्वा यथा ब्राह्मण पुङ्गवाः। आह्वयाञ्चक्रिरे तत्र शक्रादीन् विबुधोत्तमान् ऋष्यशृङ्गादयो मन्त्रैः शिक्षाक्षरसमन्वितैः गीतिभिर्मधुरैः स्निग्धैः मन्त्राह्वानैर्यथार्हतः। होतारो ददुरावाहय हविर्भागान् दिवौकसां न चाहुतम् अभूत् तत्र स्खलितं वा न किञ्चन। दृश्यते ब्रह्मवत् सर्वं क्षेमयुक्तं हि चक्रिरे। न तेष्वः सुश्रान्तो वा क्षुधितो वा न दृश्यते ना विद्वान् ब्राह्मणः कश्चिन् नाशतानुचरस्तथा। ब्राह्मणा भुञ्जते नित्यं नाथवन्तश्च भुञ्जते तापसा भुञ्जते चापि श्रमणाश्चैव भुञ्जते। वृद्धाश्च व्याधिताश्चैव स्त्रीबालाश्च तथैव च अनिशं भुञ्जमानानां न तृप्तिः उपलभ्यते। दीयतामन्नं वासांसि विविधानि च इति संचोदितास्तत्र तथा चक्रुरनेकशः। अन्नकूटाश्च दृश्यन्ते बहवः पर्वतोपमाः दिवसे दिवसे तत्र सिद्धस्य विधिवत्तदा। नानादेशादनुप्राप्ताः पुरुषाः स्त्रीगणास्तथा अन्नपानैः सुविहिताः तस्मिन् यज्ञे महात्मनः। अन्नं हि विधिवत् स्वादु प्रशंसन्ति द्विजर्षभाः अहो तृप्ताः स्म भद्रं ते इति शुश्राव राघवः। स्वलङ्कृताश्च पुरुषा ब्राह्मणान् पर्यवेशयन् उपासन्ते च तानन्ये सुमृष्टमणिकुण्डलाः। कर्मान्तरे तदा विप्रा हेतुवादान् बहूनपि
प्राहुः सुवाग्मिनो धीराः परस्पर जिगीषया दिवसे दिवसे तत्र संस्तरे कुशला द्विजाः सर्वकर्माणि चक्रुस्ते यथा शास्त्रं प्रचोदिताः नाषडङ्गविदत्रासीन् नाव्रतो नाबहुश्रुतः सदस्यास्तस्य वैराग्यो नावाद कुशलो द्विजः प्राप्ते यूपोच्छ्रये तस्मिन् षड्बैल्वाः खादिरास्तथा तावन्तो बिल्वसहिताः पर्णिनश्च तथा परे श्लेष्मात्कमयोदिष्टो देवदारुमयस्तथा द्वावेव तत्र विहितौ बाहुभ्यस्तपरिग्रहौ कारिताः सर्व एवैते शास्त्रज्ञैर्यज्ञकोविदैः शोभार्थं तस्य यज्ञस्य काञ्चनालङ्कृताभवन् एकविंशतियूपास्ते एकविंशत्यरत्नयः वासोभिरेकविंशद्भिः एकैकं समलङ्कृताः विन्यस्ता विधिवत् सर्वे शिल्पिभिः सुकृता दृढाः अष्टास्त्रयः सर्व एव श्लक्षणरूपसमन्विताः आच्छादितास्ते वासोभिः पुष्पैर्गन्धैश्च पूजिताः सप्तर्षयो दीप्तिमन्तो विराजन्ते यथा दिवि इष्टकाश्च यथा न्यायं कारिताश्च प्रमाणतः चितोऽग्निः ब्राह्मणैस्तत्र कुशलैः शिल्पकर्मणि सचित्यो राजसिंहस्य सञ्चितः कुशलैर्द्विजैः गरुडो रुक्मपक्षो वै त्रिगुणोऽष्टादशात्मकः नियुक्ताः तत्र पशवः तदुद्दिश्य दैवतम् पुरगाः पक्षिणश्चैव यथा शास्त्रं प्रचोदिताः शामित्रे तु हयस्तत्र तथा जलचराश्रये ऋषिभिः सर्वमेवैतन्नियुक्तं शास्त्रतस्तदा पशूनां 300 तत्र यूपेषु नियतं तदा अश्वरत्नोत्तमं तत्र राज्ञो दशरथस्य कौसल्यातं हयं तत्र परिचर्य समन्ततः कृपाणैर्विषशारैनं त्रिभिः परमया मुदा पतत्रिणा तदा सार्धं सुस्थितेन च चेतसा असवद् रजनीमेकां कौसल्या धर्मकाम्यया होताध्वर्युस्तथोद्गाता हस्तेन समयोजयन् महिष्या परिवृत्यार्थं वावातामपरां तथा पतत्रिणः तस्य वपाम् उद्धृत्य नियतेन्द्रियः ऋत्विक् परम संपन्नः श्रपयामास शास्त्रतः धूमगन्धं वपायास्तु जिघ्रति स्म नराधिपः यथा कालं यथा न्यान्यं निर्णुदन् पापमात्मनः हयस्य यानि चाङ्गानि तानि सर्वाणि ब्राह्मणाः अग्नौ प्रास्यन्ति विधिवत् समस्ताः षोडशर्त्विजः प्लक्षशाखासु यज्ञानाम् अन्येषां क्रियते हविः अश्वमेधस्य यज्ञस्य वैतसो भागयिष्यते
त्रहोश्वमेधः संख्यातः कल्पसूत्रेण ब्राह्मणैः चतुष्टोममहस्तस्य प्रथमं परिकल्पितम् उक्थ्यं द्वितीयं संख्यातम् अतिरात्रं तथोत्तरम् कारिताः तत्र बहवो विहिताः शास्त्रदर्शनात् ज्योतिष्टोमायुषी चैवम् अतिरात्रौ च निर्मितौ अभिजिद्वेष्वजिच्चैवम् आप्तोर्यामौ महाक्रतुः प्राचींहोत्रे ददौ राजा दिशं स्वकुलवर्धनः अध्वर्यवे प्रतीचिं तु ब्राह्मणे दक्षिणां दिशम् उद्गात्रे तु तथोदीचीं दक्षिणैषा विनिर्मिता अश्वमेधे महायज्ञे स्वयंभूविहिते पुरा क्रतुं समाप्य तु तदा न्यायतः पुरुषर्षभः ऋत्विग्भ्यो हि ददौ राजा धरां तां कुलवर्धनः एवं दत्त्वा प्रहृष्टो भूच्छ्रीन्मान् इक्ष्वाकुनन्दनः ऋत्विजस्त्वब्रुवन् सर्वे राजानं गतकिल्बिषम् भवानेव महीं कृत्स्नाम् एको रक्षितुमर्हति न भूम्या कार्यमस्माकं न हि शक्ताः स्म पालने रताः स्वाध्यायकरणे वयं नित्यं हि भूमिप निष्क्रियं किञ्चिदेवेह प्रयच्छतु भवानिति मणिरत्नं सुवर्णं वा गावो यद्वा समुद्यतं तत्प्रयच्छ नृपश्रेष्ठ धरण्यान प्रयोजनम् एवमुक्तो नरपतिः ब्राह्मणैर्वेदपारगैः गवां शतसहस्राणि दशतेभ्यो ददौ नृपः 10 कोटिं सुवर्णस्य रजतस्य चतुर्गुणम् ऋत्विजस्तु ततः सर्वे प्रददुः सहितावसु ऋष्यशृङ्गाय मुनये वसिष्ठाय च धीमते ततस्ते न्यायतः कृत्वा प्रविभागं द्विजोत्तमाः सुप्रीतमनसः सर्वे प्रत्यूचुमुर्दिता भृशम् ततः प्रसर्पकेभ्यस्तु हिरण्यं सुसमाहितः जाम्बूनदं कोटिसंख्यं ब्राह्मणेभ्यो ददौ तदा दरिद्राय द्विजायाथ हस्ताभरणमुत्तमम् कस्मैचिद्याचमानाय ददौ राघवनन्दनः ततः प्रीतेषु विधिवत् द्विजेषु द्विजवत्सलः प्रणामम् अकरोत्तेषां हर्षव्याकुलितेन्द्रियः तस्याशिषोऽथ विविधा ब्राह्मणैः समुदाहृताः उदारस्य नृवीरस्य धरण्यां पतितस्य च ततः प्रीतमना राजा प्राप्य यज्ञमनुत्तमम् पापापहं स्वर्णयनं दुस्तरं पार्थिवर्षभैः ततो ब्रवीदृश्यशृङ्गं राजा दशरथस्तदा कुलस्य वर्धनं तत्तु कर्तुम् अर्हसि सुव्रत तथेति च स राजानम् उवाच द्विजसत्तमः भविष्यन्ति सुता राजन्श्चत्वारस्ते कुलोद्वहाः
तस्य वाक्यं मधुरं निशम्य प्रणम्य तस्मै प्रयतो नृपेन्द्रः जगामहर्षं परमं महात्मा तमृष्य शृङ्गं पुनरप्युवाच। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 14 सर्गः।